ओरब्रह्मणे नम ओं श्रीकृष्णपरब्रह्मणे नम चतुर्दशो अध्यायः चतुर्दशो अध्यायः गुणत्रय विभाग योगः गुणत्रयविभागयोगः श्रीभगवानुवाच श्रीभगवानुवाच उदासीनवदासीनो उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणैर्यो न विचाल्यते गुणैर्यो न विचाल्यते गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव गुणा वर्तन्त इत्येव यो वतिष्ठति नेङ्गते यो वतिष्ठति नेङ्गते उदासीन वदासीनो गुणैर्यो न विचाल्यते उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव यो वतिष्ठति गुणा <unaves> वर्तन्त इत्येव योवतिष्ठति नेङ्गते उदासीनवदासीनो <c Priachsen> गुणैर्यो न विचाल्यते वर्त <st> तंत इत्येव वा यो वतिष्ठति नेंगते. उदासीन वदासीनो गुनैर्यो नविचाल्यते. गुनावत्तंत इत्य वयो समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः समलोष्टाश्मकाञ्चनः स्वस्थः समलोष्टाष्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः तुल्यनिन्दात्मसंस्तुतिः सम

ष्टाश्म काञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः समदुःखसुख स्वस्थः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागे सर्वारम्भ परित्यागे गुणातीतस्स उच्यते गुणातीतस्स उच्यते पमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीत स उच्यते सर्वारम्भपरित्यागी गुणातीतस्य स उच्यते मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातितस्स उच्यते मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातितस्य स उच्यते मानचयो व्यभिचारेणा मानचयो व्यभिचारेणा भक्ति योगेन सेवते भक्ति योगेन सेवते सगुणां समतीत्यैतान् सगुणां समतीत्यैतान् ब्रह्मा भूयाय कल्पते ब्रह्मा भूयाय कल्पते मां च योऽव्यभिचारेण भक्तियोगेन सेवते माम् च योऽव्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्येतान् ब्रह्मभूयाय कल्पते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते मां चयोव्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते मां च यव्यभिचारेण भक्तियोगेन सेवते ैतान्ते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य शाश्वतस्य च धर्मस्य सुखस्य कांतिकस्य च सुखस्य कांतिकस्य च ब्रह्मनो हि प्रतिष्ठा अमृतस्य व्ययस्य च ब्रह्मनो हि प्रतिष्ठा अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य कांतिकस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ब्रह्मणो हि प्रतिष्ठाः अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ब्रह्मणो हि प्रतिष्ठाहमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् ब्रह्म योगशास्त्रे योगशास्त्रे श्री कृष्णार्जुना संवादे श्री कृष्णार्जुना संवादे गुणत्रय विभाग योगो नाम चतुर्दशोध्ययः गुणत्रय विभाग योगो नाम चतुर्दशोध्ययः हरिः ॐ तत्सत् हरिः ॐ तत्सत्